ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् वेङ्कटनाथाय विद्महे सच्चिदानन्दाय धीमहि तन्नो राघवेन्द्रप्रचोदयात् ॐ वेङ्कटनाथाय विद्महे तिम्मण्णपुत्राय धीमहि तन्नो राघवेन्द्रप्रचोदयात् प्रह्लादाय विद्महे व्यासराजाय धीमहि तन्नो राघवेन्द्रप्रचोदयात्